नारायण नारायण जय जय गोविंद राधा जय जय गोविंद नारायण नारायण।
इत्युक्त्वा भीतो गुरुपुत्रौ असुरेन्द्रं द्रष्टुं गतौ। तदप्रियम् श्रुत्वा दुस्सहेन कोपेन चलत्कारतः हिरण्यचित्रः प्रह्लादं हन्तुं तम् आह्वयामास। अञ्जलिं बद्ध्वा प्रह्लादः पितरं प्रति आगच्छति। हे दुर्मणिकं मन्दात्मन् मच्चासन परामुखं त्वामत्येव याक्षयं नेष्यामि। कुल भेदकर मयि क्रुद्धे त्रयो लोकाः कम्पन्ते। मूल तस्य फलेन मम हेमनं करोषि। हे राजन् न केवलं मम भवतोऽपि बलं हरिदेव। यः भवते वरान् दत्तवान् सः ब्रह्मदेवोऽपि श्री हरिदास एव। Thank you.
भर्तुः एतादृशं रूपं न द्रष्टुं नापि श्रुतम्। तात प्रह्लाद स्वपित्रे कुपितं प्रभुं प्रशमय, सः त्वयि वात्सल्यादेव प्रसन्नः भविष्यति। भगवत्करस्पर्शेन पवित्रीकृतः प्रह्लादः नरसिंहं स्तौति। ब्रह्मादय सुरगणा मुनयोथ सिद्धाः सत्त्वैकदानमदयो भजसां प्रवाहैः नाराधितुं कुरु गुणैः अधुनापि पितृः किं तोष्टुमर्हति समे हरिरुग्रजातेः वाहं व्रज प्रभव ईशतमोधिके प्रह्लादः जनानां भक्तिसिद्ध्यर्थं तपः कुर्वन्नास्ते।